100。या श्री स्वयं सुकृतिनां भवनेषु लक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वां नताहस्म परिपालय देवि विश्वं। नमस्कारः, अहमस्मि नीतीश भारद्वाजः। अहं च अस्मि लता वशिष्ठः। शारदीय नवरात्र व्रतचारिभ्यः भवद्भ्यः सर्वेभ्यः अपि वीक्षकगणेभ्यः नवरात्र पर्वणः शुभकामनाः। नीतीश, किम् अस्ति अद्यतने वार्तावल्याः नवे नवरात्र पर्व विशेषे च वार्तावलीति कार्यक्रमे विशिष्टं प्रस्तोतुम् इति? इह वदामि। दर्शकाः, यथा पूर्वं सर्वादौ सुभाषितं श्रोष्यन्ति भवन्तः, ततः अनन्तरं च जगति समाचर्यमाणाः गतिविधयः प्रस्तोष्यन्ते अस्माभिः। वीक्षकाः वृत्तविशेष प्रस्तुतिक्रमे वैज्ञानिकं शरद् ऋतुचर्यापरं वृत्तमेव भवेत् अत्र प्रकाशितम्। ततः परमत्र साक्षात्कार प्रभागे विशिष्टातिथिना समं संवादः, अतिथिपरिचयं च यथाकालं प्रकाशयिष्यामः। संस्कृतरसपिपासवः दर्शकाः, अन्ते तावत् सङ्गीतनिर्झरीं माहि विस्मरन्तु इति। आयान्तु अधुना अर्धहोरात्मकस्य एतस्य कार्यक्रमस्य समारम्भे सर्वादौ सुभाषितं शृण्वन्तु। अनुत्थाने ध्रुवो नाशः प्राप्तस्यानागतस्य च प्राप्यते फलमुत्थानाल्लभते चार्थसंपदम्। उद्यमशीलता के अभाव में प्राप्त एवं प्राप्तव्य दोनों का ही नाश निश्चित है। उद्यम करने से वांछित फल प्राप्त होता है और उसी से आर्थिक संपन्नता मिलती है, अतः मनुष्य को सदैव उद्यमशील रहना चाहिए। Without endeavor, both current achievements and future aspirations are certain to be destroyed. Desired outcomes and economic prosperity can be attained only through proactive approach. Therefore, one should always be assiduous. ज्ञान प्रबोधकं सुभाषितं हि एतत् संस्कृत व्रतचारिभ्यः नूनं हि प्रेरितं स्यात्। दर्शकाः, इदानीं गतसप्ताहे अधिजगत् आचर्यमाणानां प्रमुख घटनाक्रमाणाम् अवबोधनार्थं प्रवाही वार्ताः प्रस्तूयन्ते। प्रधानमंत्री नरेंद्र मोदी महाराष्ट्र यात्रावधौ पोहरा देवी स्थिते जगदम्बा मातुः मंदिरे पूजामनुष्ठितवान्। ततः च असौ संत सेवालाल महाराज संत राम राव महाराज इत्यनयोः समाधिस्थलयोः श्रद्धांजलिमपि अर्पितवान्। सममेव प्रधानमंत्री मोदी महाराष्ट्रस्य ठाणे स्थले अनेकासां विकास परियोजनानां शिलान्यासं उद्घाटनमपि कृतवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः राजस्थान प्रवासावधौ माउंट आबू इत्यत्र स्वच्छाय स्वस्थाय च समाजाय आध्यात्मिकता इत्येतस्मिन् विषये प्रजापिता ब्रह्माकुमारी ईश्वरीय विश्वविद्यालयेन आयोजितं कार्यक्रमं सम्बोधितवती अथ उक्तवती यत् स्वच्छता न केवलं बाह्यस्थिते वातावरणे एव प्रत्युत अस्माकं विचारेषु कर्मसु अपि अपेक्षिता भवति। भारत यात्रायै आगतः जमैका देशस्य प्रधानमंत्री डॉक्टर एंड्रयू होलनेस इत्येषः नवदिल्ल्यां प्रधानमंत्रिणा नरेंद्र मोदी इत्यमुना समं प्रतिनिधिमण्डलस्तरीयां वार्तां समाचरितवान्। निज यात्रावधौ जमैका प्रधानमंत्री राष्ट्रपतिम् अथ उपराष्ट्रपतिम् अपि मिलितवान्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायाम् आचरिते मन्त्रिमण्डलोपवेशने कृषकाणाम् आयवर्धनार्थं महत्वपूर्णः निर्णयः गृहीतः। तावत् मध्यमवर्गीय परिवाराणां खाद्यसुरक्षा सम्बद्ध निर्णयः अपि एतस्मिन् मन्त्रिमण्डलोपवेशने स्वीकृतः। हरियाणा राज्ये विधानसभा निर्वाचनाय मतदानं शान्तिपूर्वकं सुचारुतया च सम्पन्नम्। इतः पूर्वं जम्मू कश्मीरे अपि अन्तिमचरणात्मकं विधानसभा निर्वाचनं सम्पन्नतां गतम्। द्वयोः प्रदेशयोः मतगणना अक्टूबर मासस्य अष्टमे दिनाङ्के भविष्यति। तदनु निर्वाचन परिणामाः अपि तद्दिने एव घोषयिष्यन्ते। अनतिचिरमेव हिन्दू स्वयं सेवक संघस्य कैनाडा देशस्य पूर्व संभागस्य आवासीय शिबिरम् आयोजितं गतम्। संस्कृत भारती संघटनस्य कैनाडा प्रभागेन अपि एतेन शिबिरेण सह टोरंटो नगरे कार्यकर्तृणाम् अभ्यास वर्गः आयोजितः। एतस्मिन् कार्यकर्तृवर्गे षोडश कार्यकर्तारः सहभागम् कुर्वन्।
मातुः दुर्गायाः उपासनापरं नवदिवसात्मकं शारदीय नवरात्र पर्व देशे सोत्साहं समाचर्यमाणम्। प्रतिदिनं प्रातःकालादेव मातुः दुर्गायाः पूजार्थं मन्दिरेषु श्रद्धालूनां सागरः नयनगोचरी भवति। वीक्षकाः सनातन परंपरा क्रमे वर्णितानि पर्वादीनि न केवलं इष्टदेवानां पूजा विशिष्टादिकम् एव बोधयन्ति, प्रत्युत मासविशिष्टेषु परिपाल्यमानानां एतेषां पर्वणां वैज्ञानिकम् अपि महत्त्वं भवति। समीचीनं भाषते। दर्शकाः, साम्प्रतं शरद ऋतोः समारम्भेण सममेव शारदीयं नवरात्र पर्वानुष्ठानम् अस्ति आचर्यमाणम्। तावत् शरद ऋतोः शरद ऋतुचर्यायाः अथ शारदीय नवरात्र व्रतस्य परस्परं वैज्ञानिकं हि सम्बन्ध विशेषम् अधुना प्रस्तुमः वृत्त माध्यमेन एतेन। समृद्धे भारतीय वाङ्मये आयुर्वेदः अद्वितीय ज्ञानार्णवः अस्ति। अस्य ग्रन्थस्य वैशिष्ट्यम्, उपयोगिता च भारतीय मनीषिभिः विविधसहितानां गहनाध्ययनैः परिभाषिता। तदनु आयुर्वेदस्य सिद्धान्तेषु हितायु, सुखायु, स्वास्थ्य, चिकित्सा, ऋतुचर्या, दिनचर्या, स्वस्थवृत्त, रसायनादि विषयाणां महत्त्वं सविस्तरं प्रतिपादितम्। ऋतूनाम् अनुसारं वायु, जल, तापमान, मृत्तिका, वृक्ष, वनस्पत्यादिषु च परिवर्तनं भवति। अतः अस्माभिः तदनुसारं जीवनशैल्याहारयोः परिवर्तनं कर्तव्यमिति आयुर्वेदे षड् ऋतवः इत्थं वर्णिताः। मासैर्द्विसङ्ख्यैर्माघाद्यैः क्रमात् षड् ऋतवः स्मृताः, शिशिरोऽथ वसन्तश्च ग्रीष्मो वर्षा शरद्धिमाः। तत्र माघ फाल्गुन मासयोः शिशिर ऋतुः, चैत्र वैशाख मासयोः वसंत ऋतुः, ज्येष्ठाषाढ मासयोः ग्रीष्म ऋतुः, श्रावण भाद्रपद मासयोः वर्ष ऋतुः, आश्विन कार्तिक मासयोः शरद ऋतुः, मार्गशीर्ष पोष मासयोः हेमंत ऋतुः च भवन्ति। तद्यथा वर्षा शीतो चित्तांगानां सहसैवार्क रश्मिभिः, तप्तानां संचितं वृष्टौ पित्तं शरदि कुप्यति। अर्थात् सूर्यस्य प्रखर किरणैः औष्ण्यं प्राप्य यदा वर्षर्तौ शरीरे सात्म्यं जायते, तदा शरीरे संचितं पित्तं शरद ऋतौ कुपितं भवति। एतदर्थं तिक्त मधुर कषाय रसयुक्तं, शाल्युष अम्ल मधुर रसयुक्तं लघ्वाहारं च सेवनीयम्। ऋतौ जातानां फलानाम् आहारः तस्मिन्नेव ऋतौ श्रेयस्करः भवति। आधुनिक वैज्ञानिकाध्ययनेन ज्ञायते यत् नित्यं पर्याप्त मात्रायां फलानां सेवनं स्वास्थ्याय लाभप्रदं भवति। तावत् अष्टांग हृदयानुसारं शरद ऋतोः परिहर्तव्यांशानां ज्ञानमपि अत्यावश्यकम्। रात्रौ यवक्षारस्य, अतिभोजनस्य, दधि तैल वसायुतानां पदार्थानां सेवनं नैव कर्तव्यम्। तदनु शरद ऋतौ अतितीक्ष्णोष्णद्रव्याणां सेवनं, दिवाशयनम्, आतपे चिरकालं यावत् उपवेशनादिकं वा अहितकरं भवति। शरद ऋतौ उपवासाचरणं स्वास्थ्यप्रदं भवति। अत एव भारतीयसंस्कृतौ शरद ऋतोः आरम्भे शारदीय नवरात्रावसरे नवदिवसात्मकः उपवासः अस्ति समुपवर्णितः। शरद ऋतुकाले विशेषव्यवहारकारणात् शरीरवेदना, संक्रमणं, रोग प्रतिरोधक शक्ति क्षयादयः समस्याः भवितुमर्हन्ति। अतः समुचिताहार विहारस्य, स्वस्थवृत्तस्य, सद्व्रतस्य, दिनचर्यायाः, रात्रिचर्यायाः च समुचितपालनम् आवश्यकं भवति। आयुर्वेदसम्बद्धेषु ग्रन्थेषु न केवलं चिकित्सकीय विषयाणां वर्णनं प्राप्यते, प्रत्युत जीवनपर्यन्तम् आचरणव्यवहार दैनन्दिनजीवनादीनामपि आचारसंहिता अत्र समुपदिष्टा। वार्तावलीवृत्तं डीडी न्यूज। शक्तिस्वरूपिणीं दुर्गादेवीं समाराधयन्तः समीक्षकाः, विविधज्ञानशक्तिस्वरूपसमन्विताः देवीस्वरूपिण्यः नार्यः तु सदैव समाजम् उच्चशिखरं प्रापितवत्यः, अत्र नास्ति सन्देहः। सर्वथा समीचीनम्। अथ साम्प्रतमपि सन्ति तथा नारीविशिष्टाः, या हि खलु वैज्ञानिकवैदिकसंस्कृतेः प्रचारपुरस्सरं समाजम् उद्दीपयन्ति। दर्शकाः, एतासु एव नारीविशिष्टासु अन्यतमा अस्ति डाक्टर् आरती वी बी इत्येषा। आयान्तु जानीमः वैदिकज्ञानसमन्वितान् डाक्टर् आरती महोदयायाः विचारान्।
नमस्कारः वार्तावली कार्यक्रमस्य तृतीया प्रभागे एतस्मिन् डॉक्टर आरती वी बी वर्यायै सस्वागतं नमः नमांसि नमांसि महोदये भारतीय ज्ञान परंपरायाः अनेकेषु क्षेत्रेषु भवती सततं कार्यलग्ना अस्ति तावत् अत्र महिलानां योगदानमपि सविस्तरं वर्णितम् अस्ति सनातन धर्मे महिलानां योगदान विषये भवती किं चिन्तयति प्रथमतया सर्वेभ्यः नमस्कारः महिलानां विषये वा पुरुषाणां विषये वा समदर्शित्वं वर्तते सनातन धर्मे विशेषतया अस्मिन् सृष्टौ स्त्रीत्वं पुंस्त्वं शक्तिद्वयं यदस्ति तस्य बहु विशेष कार्यं भवति अतः द्वयोः अपि समान आदरः समान स्थानं वर्तते चिरकालात् वयं पश्यामः सर्वेषु क्षेत्रेषु गृह्यकार्याणि भवेयुः अथवा वृत्तिकार्याणि यथा कृषिः भवेत् राजनीतिः भवेत् शासनं भवेत् युद्धः भवेत् अन्यान्यक्षेत्रेषु सर्वत्र स्त्रीणामपि वर्तन्ते वयं पश्यामः शासनेषु काव्येषु शास्त्रेषु वेदवेदान्तानां सर्वत्र तत्र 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 उल्लेखाः वर्तन्ते पुराणेषु एवं सर्वत्र पश्यामः स्त्रीणां च पुरुषाणां च समानभागित्वं सर्वत्र दृश्यते मनुस्मृत्याम् एवम् उक्तमस्ति द्विविधा कृतात्मानो देहमर्धेन पुरुषो भवत् अर्धेन नारी तस्यां स विराजमसृजत् प्रभुः इति बहु शोभनं महोदये तावत् मम अग्रिमः प्रश्नः अस्ति विगतेभ्यः त्रयोविंशतिवर्षेभ्यः भवती अध्यापयति तत्र भवत्या विभु अकाडेमी संस्था अपि स्थापिता अस्ति तत्र छात्रेषु अध्ययनाध्यापनानन्तरं तत्र छात्रेषु किं परिवर्तनं भवती अनुभवति यदा ते भारतीयज्ञानपरम्परायाः अध्ययनं कुर्वन्ति संस्कृतं नाम केवलं माध्यमम् अस्ति संस्कृते लोकः एव अस्ति समस्त भारतीयता एव तत्र विद्यमाना अस्ति अतः यदा साक्षात् विषयाणां मूलेभ्यः एव ज्ञानं प्राप्नुवन्ति तदानीम् अस्माकं छात्राणां बहु सन्तृप्तिः वर्तते सन्तृप्तिः जायते ते वदन्ति तेषां फीड्बैक् प्राप्यते अस्माभिः तर्हि ते वदन्ति वयं न जानीमः स्म वयं विकिपीडिया पठामः वाट्सप् पठामः अत्र तत्र सर्वे तेषां तेषाम् अभिप्रायान् वदन्ति किन्तु मूलतया किमस्ति रामस्य विषये सर्वे वदन्ति किन्तु रामायणे किम् उक्तमस्ति मूलरामायणे कृष्णस्य विषये अभिप्रायाः बहवः किन्तु भागवते साक्षात् महाभारते साक्षात् कथं कृष्णस्य चित्रणमस्ति अस्माकं धर्मसंस्कृति आचारविचाराणां विषये बहूनां अभिप्रायाः सदभिप्रायाः दुरभिप्रायाः सर्वे सन्ति किन्तु एतन्मध्ये सत्यं किं वाट् इस् द फ्याक्ट् इति वास्तवं किं तद् बहु आवश्यकी अस्ति आवश्यकमस्ति अतः यदा ते पठन्ति उपनिषदाम् अनन्तरं पातञ्जलयोगसूत्रस्य एवम् अन्यान्यशिल्पशास्त्रस्य सङ्गीतस्य संस्कृतस्य च एवं काव्यशास्त्राणाम् एवं मूलग्रन्थानां यदा परिचयः साक्षात् कार्यते तेषां बहु सेटिस्फाक्षन् सन्तृप्तिः वर्तते अब्बा इदानीं स्पष्टतया यदस्ति तदेव ज्ञानं यथार्थज्ञानं प्राप्तम् इति सन्तुष्टिः भवति तेन सह अस्माकं मूल भवनानाम् अस्माकं वास्तुशिल्पस्य साक्षात् परिचयः प्राप्यते चेत् द्वयोः इण्टेग्रिटि कर्तुं शक्यते तथा अस्ति अतः मिलित्वा शास्त्राणां काव्यानां संस्कृतस्य भारतीय इतिहासस्य भारतीयशिल्पशास्त्रस्य सङ्गीतस्य एवम् एतेषां सर्वेषां वयं निरन्तरम् अध्ययनं चर्चाः कुर्मः एव महोदये एतेन सम्बद्धः एव मम अग्रिमः प्रश्नः अस्ति यत् सत्यमपि अद्भुतविचक्षणवैज्ञानिकसंस्कृतभाषायां संस्कृतपरम्परायां पुनरपि कथं युवानः पाश्चात्यसंस्कृतिं प्रति अधिकं तत्र समुत्सुकाः भवन्ति मूलकारणम् एवमिति मन्ये अस्माकं धर्मः च संस्कृतिश्च न केवलं प्रचारार्थम् आचारार्थम् अस्ति किन्तु यद् वेस्टर्न् इन्फ्लुयेन्स् अस्ति खलु तत्र प्रचारस्य बहु उत्सुकता अस्ति अतः मुग्धजनानां विशेषतया युवजनानां यस्मिन् वयसि बहु सन्तोषः अपेक्ष्यते फन् लविङ्ग् भवन्ति तस्मिन् वयसि ते तदेव शृण्वन्ति अतः तत्र आकर्षिताः भवन्ति शास्त्ररीति इति काचन अस्ति तद् शास्त्रपरम्परा इति काचन अस्ति तत्र
एकदम भारतीय शैल्या वर्तते एवं आधुनिक अकाडेमिक स्ट्रक्चर मध्ये यत् सर्वम् अस्ति तत् सर्वं किञ्चित् एवं योजयित्वा योजयित्वा संस्कृतस्य अपि शास्त्राणामपि परिचयं कारयामः शास्त्रं नाम केवलं वृद्धानां रिटैर्ड् जनानाम् इति न शास्त्रं नाम शासनात् शंसनात् शास्त्रम् इत्याहुः शास्त्रं नाम अस्माकं प्रिस्क्रिप्टिव् डिस्क्रिप्टिव् अस्माकं जीवने यत् करणीयं न करणीयम् अनुभवेन बै ट्रायल्स् एण्ड् एरर्स् बहु शतमानेभ्यः सहस्रमानेभ्यः मनुष्याणाम् अस्माकं पूर्वजानां ज्ञानं यदस्ति तद् दत्तमस्ति तदेव शास्त्रम् अतः इट् इस् फार् आल् टैम्स् शास्त्राणां सार्वजनिक उपयोगः सार्वकालिक उपयोगः अस्ति इति वयं वि हाव् टु अप्डेट् अनेकि अस्माकं शैली किञ्चित् भिन्ना भवेत् अस्माकं पैकेजिङ्ग् किञ्चित् भिन्ना भवेत् तन्निमित्तं बहु प्रयत्नः क्रियते मया अस्माभिः सर्वैः अतः इट् वर्क्स् शनैः शनैः भवति साक्षात् एकस्मिन् दिने परिवर्तनं न शक्यते महानतया शक्यते अत्र भवती तत्र बालानां छात्राणां युवकानां अन्येषामपि तत्र विकासार्थं वैयक्तिकविकासार्थम् औपचारिकं प्रशिक्षणमपि प्रददाति एतदहं जानामि किम् अस्ति तत्र भवती किं तत्र शिक्षयति अस्माकं प्रकल्पद्वयम् अस्ति एकं तु कार्पोरेट् ट्रेनिङ्ग् बेङ्कर्स् ट्रेनिङ्ग् तत्सर्वं कुर्मः द्वितीयं तु संस्कृतस्य भारतीयानां विद्यानां च पाठनम् अध्यापनं संशोधनं तत्सर्वं क्रियते तत्र पुनः भागद्वयम् अस्ति ज्येष्ठानां बालानाम् इति बालानां निमित्तं विशेषतया अस्माकं कथासरण्यः भवन्ति च सरण्यः बहु वर्तन्ते बालाः एवं प्रतीक्षां कुर्वन्ति कदा कदा वाट् नेक्स्ट् इति एवं प्रचलति तत्र बहु अनौपचारिकरीत्या न केवलं कथाः कथयन्ते किन्तु अपि च श्लोकाः यथा गङ्गे शैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु इति प्रतिदिनम् एवं श्लोकम् उक्त्वा एव स्नानं करोतु सप्तनदीनां स्मरणं करोतु एवं किञ्चित् व्यावहारिकं ज्ञानं नैतिकं व्यावहारिकं ज्ञानम् आमां कार्पोरेट् मध्ये तत्र किं प्रशिक्षणं भवती ददाति महोदय कार्पोरेट् तु पृथक् अस्ति इट्स् अ कार्पोरेट् ट्रेनिङ्ग् ओन्ली एक्चुलि किन्तु तत्र इण्डिक् इन्पुट्स् भारतीयविषयाः भारतीय एक्साम्पल्स् उदाहरणानि बहु विपुलतया भवन्ति अनेन बहवः बहु सन्तुष्टाः भवन्ति वा एकम् उदाहरणं महोदय हा इदानीं पश्यतु टीम् मेनेज्मेण्ट् टीम् स्किल्स् इति अस्ति टीम् स्किल्स् तदानीं गुड् टीम् अण्ड् बेड् टीम् इति वदामः अहं किं करोमि अहं महाभारतस्य कुरुक्षेत्रयुद्धस्य उदाहरणं स्वीकरोमि तत्र गुड् टीम् अण्ड् बेड् टीम् पाण्डवानां गणः पाण्डवानां पक्षे तु सम्पन्मूलानि न्यूनानि संख्या अपि न्यूना दे वर् इन् डिसड्वाण्टेज् रैट् सत्यं कौरवाणां तु अधिकारः आसीत् सम्पत् अपि अधिकम् आसीत् संख्या अपि बृहती आसीत् किन्तु कौरवेषु परस्परवैरः परस्पर अविश्वासः किन्तु अनन्तरं दुर्योधनस्य स्वार्थः शाठ्यम् आपर्चुनिसम् तत्सर्वं कर्णस्य आपर्चुनिस्टिक् मेण्टालिटि एतत् सर्वम् आसीत् तन्निमित्तं दट् टीम् फेल्ड् सत्यं पाण्डवानां टीम् मध्ये देवर् टु लीडर्स् मेण्टर् यः आसीत् मार्गदर्शकः कृष्णपरमात्मा सर्वे तस्य प्रश्नातीतभक्त्या शृण्वन्ति स्म तस्य निर्देशं सर्वेषां स्पष्टता आसीत् कस्यापि स्वार्थः वा मध्ये परस्परवैरं वा नासीत् अतः दट् वास् ए गुड् टीम् कथं वाट् एकस्मिन् गणे के सद्गुणाः भवेयुः के दुर्गुणाः न भवेयुः इति चर्चा कुरुक्षेत्रयुद्धस्य उदाहरणेन वयं तथा कारयामः बहु शोभनं महोदये भवादृशाः विदुष्यः एव भारतीयसंस्कृतेः प्रचारप्रसारं कुर्वन्ति सर्वत्रैव सर्वेषु एव क्षेत्रेषु भारतीया संस्कृतिः तत्र प्राप्नुयात् एतदर्थं प्रयतमानाः सन्ति महोदये अत्र संस्कृतसङ्गीतयोः विधाद्वये अपि भवत्याः सिद्धता अस्ति भारतीयग्रन्थेषु सङ्गीतस्य वैशिष्ट्यं वर्णितम् अस्ति तर्हि किं भारतीयसंस्कृतभाषायाः या संस्कृतभाषा अस्ति तस्याः पाठनार्थम् अध्यापनार्थं किं सङ्गीतस्य प्रयोगः सङ्गीतशास्त्रस्य प्रयोगः कर्तुं शक्यते कथं संस्कृतभाषा रुचिकरी भवितुं शक्नोति इति सङ्गीतं कस्मै न रोचते सङ्गीतं तु सर्वत्र केटलिस्ट् इव सर्वेषां विषयाणां बहु
सर्वेषु विषयेषु माधुर्यं योजयति. अस्माकं ग्रन्थेषु सङ्गीतस्य उल्लेखः अस्ति इत्येव न, सङ्गीतग्रन्थाः एव सन्ति. इदानीं वयम् अहं किं करोमि, यदा विशेषतया आध्यात्मिकविषयान् पाठयामि, ललितासहस्रनामस्य, भागवतस्य अथवा रामायणस्य मध्ये मध्ये तत्रत्य श्लोकान् उद्धृत्य गायामि अथवा गापयामि मम छात्राभिः. एवं बहु रोचते. एवं संस्कृतस्य सङ्गीतस्य योजनं बहु सफल बहु सम्यक् स्वीक्रियते जनैः. बहु शोभनं महोदये. तर्हि अत्र एकं सङ्गीतं यदि भवती दर्शकान् श्रावयतु. अस्तु अस्तु. या कुन्देन्दुतुषारहार धवला, या शुभ्रवस्त्रान्विता. चित्ताह्लादकम् आसीत् महोदये, बहु शोभनम्. तर्हि तत्र भारतीयज्ञानपरम्परायाः अध्ययनाध्यापनद्वारा भवती यूनां प्रशिक्षणं करोति, भारतीयज्ञानपरम्परायाः प्रसारं प्रचारं च करोति, न केवलं भारते प्रत्युत भारतात् बहिः अपि भवती कार्यरता अस्ति. वार्तावलीकार्यक्रमाय भवत्या समयः कल्पितः, एतदर्थमपि भवत्यै बहुशः धन्यवादाः वार्तावलीदलपक्षतः. नमस्कारः महोदये. बहु धन्यवादाः. नमस्कारः. ज्ञानप्रबोधकाः सम्प्रेरकाः च अतिथिवर्यायाः विचाराः नूनं हि दर्शकान् सम्प्रेरयिष्यन्ति इति मन्ये. आम्, संस्कृतसङ्गीतेति विधाद्वये अपि महोदयायाः सिद्धताम् अवलोक्य अहमपि अत्र कार्यक्रमस्य अग्रिमं संस्कृतसङ्गीतनिर्झरीत्याख्यं प्रभागं स्मरामि. शोभनं, किमर्थं विलम्बः? वीक्षकाः भवतां मनोमोदाय साम्प्रतं संस्कृतसङ्गीतसंवलितां सुमधुरां कर्णप्रियां च दुर्गादेवी स्तुतिं प्रस्तुमः. खड्गं चक्रगदेषु चापपरिघान्, शूलं भुशुण्डी शिरः, शङ्खं सन्दधतीं करैस्त्रिनयना, सर्वाङ्गभूषावृता, यां हन्तुं मधुकैटभौ जलजभोः तुष्टावसुप्ते हरो, नीलाश्मद्युतिमास्य पाददशका सेवे महाकालिका. त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका, सुधात्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता, अर्धमात्रा स्थिता नित्यायानुच्चाया विशेषतः, त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा. चित्ताह्लादके स्तुति संभृते संगीते एव रमते मे मनः. परं कार्यक्रमाय नियतः कालः अपि अस्माभिः अत्र अनुपालनीयः. आम्, समयः तु प्रायः अत्रैव विरामं सूचयति. दर्शकाः, अद्यतनं कार्यक्रमम् अधुना अवसानं याति. तावन् निवेदनं, नवरात्रविशिष्टे एतस्मिन् कार्यक्रमविषये अधोलिखिते सङ्केते स्वीय प्रतिक्रियाः अवश्यं लिखन्तु, अस्मान् च अधुना पुनरागमनाय अनुज्ञापयन्तु. शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणे नमोस्तुते. नमो नमः. त्वयैतद् धार्यते विश्वं, त्वयैतद् सृज्यते जगत्, त्वयैतत् पाल्यते देवि त्वमत्यन्ते च सर्वदा. विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने, तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये. महाविद्या महामाया
महामेधा महास्मृतिः महामोहा च भवती महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दा